और उधर क्यों भागा? आ इधर। ये लोग को हंसी रुकती नहीं। गन्धं समर्पयामि परमानंद सौरभ्यां परिपूर्णादिगन्धं ग्रहाणा परमं गन्धं कृपया जगदीश्वरः श्री स्वामी देवताभ्यो नमो नमः। गन्धं समर्पयामि आयनेते परायणे दुर्वारोहन्तुष्पणेः ददाच पुण्डरीकाणि समुद्रग्रहाय श्री देवताभ्यो नमो नमः। महागणपति देवताभ्यो नमो नमः। श्री स्वामी देवताभ्यो नमो नमः। ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮೋ ನಮಃ. ಮಹಾಗಣಪತಿಯನ್ನು ಮನಸ್ಸಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳಿ. ನಾವು ಮಾಡ್ತಕ್ಕಂಥ ಕೆಲಸದಲ್ಲಿ ಉನ್ನತವಾಗಿ ಅಭಿವೃದ್ಧಿಯನ್ನು ಮಹಾಗಣಪತಿ ನಮಗೆ ಅನುಗ್ರಹವನ್ನು ಮಾಡಲಿ ಅಂತ ಬಿಟ್ಟು ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ ಅಂತ ಬಿಟ್ಟು ಒಂದೊಂದು ಸಾರಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಿ. ಓಂ ಶ್ರೀಮನ್ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಃ. ಓಂ ಗಂ ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿ ಗಂ ವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮಪಮಶ್ರವಸ್ತಮಂ ಜೇತರಾಜಂ ಬ್ರಹ್ಮಣ ಬ್ರಹ್ಮಣಸ್ಪತಃ ಆನಶೃಣ್ಮನ್ನೋ ದಿವಸೀಯ ಸಾಧನಂ ಶ್ರೀಮನ್ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಃ. ಏಕದಂತಾಯ ವಿದ್ಮಹೇ ವಕ್ರತುಂಡಾಯ ಧೀಮಹಿ ತನ್ನೋ ದಂತಿ ಪ್ರಚೋದಯಾತ್. ಓಂ ನಮೋ ವಾದಪದೇ ನಮೋ ಗಣಪತೇ ನಮೋ ಪ್ರಮದ ನಮಸ್ತೆ ಅಸ್ತು ಲಂಬೋದರಾಯ ಏಕದಂತಾಯ ವಿಘ್ನವಿನಾಶನೇ ಶುದ್ಧ ಶ್ರೀವರದಮೂರ್ತಯೇ ನಮೋ ನಮಃ. ಶ್ರೀ ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ ನಮಃ. ಓಂ ಭೋ ಮಹಾಗಣಪತಿ ಮಾವಾಹಯಾಮಿ. ಓಂ ಭೋ ಮಹಾಗಣಪತಿ ಮಾವಾಹಯಾಮಿ. ಓಂ ಸ್ವಾ ಮಹಾಗಣಪತಿ ಮಾವಾಹಯಾಮಿ. ಓಂ ಭೋ ಭೋ ಸ್ವಾ ಮಹಾಗಣಪತಿ ಮಾವಾಹಯಾಮಿ. ಸ್ಥಾಪಯಾಮಿ ಪೂಜಯಾಮಿ. ಶ್ರೀ ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಃ. पुष्पवान् भजवान् भजमान् भवति श्री महागणपति देवताभ्यो नमो नमः। हरिद्राकुङ्कुमं समर्पयामि। हरिद्राकुङ्कुमानन्तर श्री स्वामी देवताभ्यो नमो नमः। अलङ्करणार्थे अक्षतान् समर्पयामि। अक्षतान् धवलां देवीं समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्ते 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 नमो नमः। श्री महागौरी देवताभ्यो नमो नमः। समर्पयामि। अलङ्करणार्थे अक्षतान् समर्पयामि। अक्षतानन्तरः श्रीदेवताभ्यो नमो नमः। धूपमग्रापयामि। वनस्पतिरसो वेदगन्धाढ्योदीपोत्तमः आग्रेय सर्वदेवानां धूपोऽयं प्रियदा। धूपमग्रापयामि। आगमानं देवानां गमनानं प्रज्ञां कुर्वे घण्टां भक्त्या देवता वानलाञ्चनं इति घण्टानादं श्रावयामि। धूपमग्रापयामि। आगमानं देवानां गमनानं प्रज्ञां कुर्वे घण्टारं भक्त्या देवता वानलाञ्चनम् इति घण्टानादं श्रावयामि। श्री महागणपति देवताभ्यो नमो नमः। ओम हाँ उधर ही डाल करके। महागणपति देवताभ्यो नमो नमः। ओम श्री स्वामी देवताभ्यो नमो नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। बाहर भी रखा हुआ है, ग्लास को बाहर ही रख लो, बाहर भी है। महागणपति देवताभ्यो नमो नमः। ओम அவங்க தண்ணி வேணும்னு சொன்னாங்க. आज्ञेति प्रजां ददहो श्रीदेवताभ्यो नमो नमः। महागणपति देवताभ्यो नमो नमः। ॐ नमो वादपतये नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने सुतास्ते वरदमूर्तये नमो नमः। श्रीमन्महागणपति देवताभ्यो नमो नमः। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री महागणपति देवताभ्यो नमो नमः। चन्द्रेण परिचिन्तयामि। अमृतोपसनोसेवनाय स्वाहा वनाय स्वाहा समनाय स्वाहा परब्रह्मणे स्वाहा। श्री महागणपति देवताभ्यो नमो नमः। नामपूजां च करिष्ये। ॐ श्रीमन्महागणपति देवताभ्यो नमः। ॐ विनायकाय नमः। ॐ विघ्नराजाय नमः। ॐ गौरीपुत्राय नमः। ॐ गणेश्वराय नमः। ॐ स्कन्दगजाय नमः। ॐ अव्ययाय नमः। ॐ बोधाय नमः। ॐ अध्यक्षाय नमः। ॐ गणाध्यक्षाय नमः। ॐ बालचन्द्राय नमः। ॐ गजाननाय नमः। मूषिकवाहनाय नमः। दैमातराय नमः मनित्यजान भक्तविघ्नाधनाय नमः एकदन्ताय त्रिभावे नमः शक्तिसहितद्राय नमः लम्बोदराय नमः शूर्पकर्णाय नमः हेमाम्बराय नमः ब्रह्मवित्तमाय नमः कालाय नमः ग्रामदाय नमः कामिनी नमः सोमसृग्निरोजनाय नमः आशानन्दाय नमः गुणातीताय नमः कल्मषं भेदकपौरकाय नमः व्यक्ताय नमः गन्धिने नमः वरदाय नमः शाश्वताय नमः रुदागमाय नमः समाहिताय नमः वक्रतुण्डाय नमः डमरिगणपते नमः बलमरिगणपते नमः बालगणपते तरुणगणपते विद्यागणपते नमः संकष्टारगणपते नमः मोदकप्रियाय नमः करिकप्रियाय नमः हेरम्बगणपते नमः लक्ष्मीकान्तगणपते बुद्धिगणपते शक्तिगणपते नमो नमः श्रीमन्महागणपति देवताभ्यो नमो नमः नामपूजां च कारयिष्ये। ॐ श्री स्वामी देवताभ्यो नमो नमः महागणपति देवताभ्यो नमो नमः। यज्ञेनाग्नमयन्तु देवाः धर्माणि प्रथमान्यासन्देहनागमहिमानां देवाः तच्चयोरारुणे मये गातुं यज्ञाय गातुं यज्ञपदे देवे सत्यरत्नास्तिर्मानसेभ्यः ऊर्ध्वं जगातपेशं नोऽस्तं नृपदेशं चतुष्पदे श्रीमहागणपति देवताभ्यो नमो नमः। ॐ वनस्पतैरसो वेदकन्दाढ्योदोपोत्तमाग्नेयदेवानां दोपोऽयं प्रियदां दोमग्रापयामि आगमासन्तु देवानां गमनासन्तु रक्षितां कुर्वे घण्टारं भक्त्या देवता वानराञ्जनं देवता वानराञ्जनम् इति घण्टानादं श्रावयामि दोमग्रापयामि आगमासन्तु देवानां गमनासन्तु रक्षितां कुर्वे घण्टारं भक्त्या देवता वानराञ्जनम् इति घण्टानादं श्रावयामि धूपमग्रापयामि श्रीमहागणपति देवताभ्यो नमो नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्य सर्वदा श्रीमहागणपति देवताभ्यो नमो नमः। ॐ गजमुखने गणपतिये निनगे वन्दने ನಂಬಿದವರ ಕಲ್ಪತರು ನೀನೇ ಗಜಮುಖನೇ ಗಣಪತಿಯೇ ನಿನಗೆ ವಂದನೆ ನಂಬಿದವರ ಪಾಲಿನ ಕಲ್ಪತರು ನೀನೇ ನೀ ಏಳು ಲೋಕದ ಅಣು ಅಣುವಿನ ಇಹ ಪರದ ಸಾಧನಕ್ಕೆ ನೀನೆ ಕಾರಣ ನೀ ಏಳು ಲೋಕದ ಅಣು ಅಣುವಿನ ಇಹ ಪರದ ಸಾಧನಕ್ಕೆ ನೀನೆ ಕಾರಣ ನಿನ್ನೊಲುಮೆ ನೋಟದ ಒಂದು ಹೊನ್ನ ಕಿರಣ ನೀಡಿದರೆ ಸಾಕಯ್ಯ ಜನ್ಮ ಪಾವನ ಗಜಮುಖನೇ ಗಣಪತಿಯೇ ನಿನಗೆ ವಂದನೆ ನಂಬಿದವರ ಪಾಲಿನ ಕಲ್ಪತರು ನೀನೇ ನಂಬಿದವರ ಪಾಲಿನ ಕಲ್ಪತರು ನೀನೇ ಶ್ರೀಮನ್ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಃ ಏಕದಂತಾಯ ವಿದ್ಮಹೇ ವಕ್ರತುಂಡಾಯ ಧೀಮಹಿ अभी उधर अनीता का दो खड़े ತನ್ನೋ ದಂತಿ ಪ್ರಚೋದಯಾತ್ ಶ್ರೀ ಸ್ವಾಮಿ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಃ ಮಹಾಗಣಪತಿ ದೇವತಾಭ್ಯೋ महागणपति देवताभ्यो नमो नमः। ओहो इधर से हाँ श्री वरदमूर्तये नमो नमः श्री महागणपति देवताभ्यो नमो नमः। श्रीमन्महागणपति देवताभ्यो स्कैन कर दो। नीराजनं सुन्दरजयामि देवता रक्षानुधारयामि श्री महागणपति देवताभ्यो नमो नमः। यज्ञेनाग्नमयन्तु देवाः स्थानिधर्माणि महिमानां चैत्र ಪೂರ್ವೇ ಸಾಧ್ಯಾः ಸन्तु ದೇವಾः। ಬೆಳಗು ಎಲ್ಲರ ಕೈ ಟಚ್ ಮಾಡಿಕೊಳ್ಳಿ। ಓಂ ಕರುಣಾವತಾರಂ ಸಂಸಾರಭಾರಂ ಋಷಿಕೇಂದ್ರಹಾರಂ ಸದಾ ವಸಂತಂ ಹೃದಯಾರವಿಂದೇ ಭವಂ ಭವಾಮಿ ಸಹಿತಂ ನಮಾಮಿ ಕರ್ಪೂರನೀರಾಜನಂ।